कृष्णार्जुन संवादे देवासुर संबंधित विभाग योग नाम षोडशोऽध्याय श्री कृष्णार्पण। अथ सप्तदशोऽध्याय। अर्जुनोवाच ये शास्त्रविधिमुत्सृज्य सजयन्ते श्रद्धयान्विता तेषां निष्ठा तु का कृष्ण सत्यमाहो रजस्तमा। श्रीभगवानुवाच श्रद्धा भवत् देहिना सा स्वभावजा सात्विकी राजसी चैव तामसी चेत् तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो श्रद्धा यच्छ्रद्धा स एव स। यजन्ते सात्विका देवान् यक्ष रक्षांसि राजस। एतान् भूतगणांश्चान्ये यजन्ते तां साजना। अशास्त्रमेतं घोरं तप्यन्ते ये तपोजना। दम्भारहङ्कार संयुक्ता कामरागबलान्विता कर्षयन्त शरीरस्थं भूतग्रामचेतस। मां चैवान्त शरीरस्थं तान् विद्या सुनिश्चयान्। आहारस्य सर्वस्य त्रिविधो भवति प्रिय। यज्ञस्तपस्तथा दानं तेषां वेदमुखं शृणु। आयुषत्वबलारोग्य सुखप्रीति विवर्धना रस्या स्निग्धा स्थिरा हृदया आहारा सात्विका प्रिया। कष्टं कष्टबलं बलमलावान्यतृष्णतीक्ष्णरुक्षविदाहीनः आहार रजस्येष्टा दुःख शोकामयप्रदा। यातयाम गतर सम्पूतिर्पर्युषितं च यत् उच्छिष्टमपि तामेज्यं भोजनं तां सप्रियम्। अफलाकाङ्क्षभिर्यज्ञो विदृष्टो य इज्यते यश्चाप्यवेत्तिमनः समाधाय स सात्विकी। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् इज्यते भर्तश्रेष्ठ तं यज्ञं विद्यधादशम्। विधिहीनमशिष्टानां मन्त्रहीनमदक्षिणां श्रद्धागेतं यज्ञं तामसं परिचक्षते। देवतेषु गुरुप्रज्ञा प्राज्ञपूजनं शौचमार्जवं ब्रह्मचर्यमहिंसां च शालीनं तपोच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायव्यसनं चैव वाङ्मयं तपोच्यते। मनःप्रसाद सौम्यत्वं मौनमात्मविग्रह भावसंशुद्धिरिचेत् तपो मानसमुच्यते। श्रद्धया परया तप्तं तपस्त्रिविधं नरति अफलाकाङ्क्षभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमान पूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमद्रवम्। गुणग्राहेण आत्मानो यत्क्रीडया क्रियते तपः परस्योत्पादनार्थं वा तत्तामसमुद्दाहकम्। दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम्। यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम्। आदेशकाले यद्दानमपात्रेभ्यश्च दीयते असत्कथमवाज्ञातं तत्तामसमुदाहृतम्। ओम तत्सि निर्देशो ब्रह्मणः त्रिविधि स्मृता ब्राह्मणस्येन वेदाश्च यज्ञाश्च महिता पुरा। तस्मादो मृत्युदाहत्य यज्ञज्ञानतपक्रिया प्रवृन्ते विधिना प्रोक्ता सत्यं ब्रह्म बाधिन। तदित्यनभिसन्धाय फलं यज्ञतपः दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः। सद्भावे साधुभावे च सदित्ये प्रयुज्यते प्रशस्ते कर्माणि तथा शब्द पार्थयुज्यते। यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते। कर्म चैव तदीर्थेयं सदित्येवाभिधीयते। अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असत्युच्यते पार्थ न च तत्प्रेत्य नो इह। ओम तत् श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदशोऽध्यायः। श्रीकृष्णार्पणमस्तु। ओम अष्टादशोऽध्याय के कर्म प्राहुर्मनीषिणा यज्ञदान तप कर्म न त्यज्यामपि चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषव्याघ्र त्रिविध सम्प्रकीर्तितः। यज्ञदान तप कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणा। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थं निश्चितं मतमुत्तमम्। नियतस्तु च संन्यासः कर्मणा नोपपद्यते मोहात् तस्य परित्यागस्तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं के क्रियते अर्जुन। संगम त्यक्त्वा फलं चैव सत्याग सात्विको मता। न द्वेष्टय कुशलं कर्म कुशलेनानुसज्जते। त्यागी सत्व समाविष्टो मेधावी छिन्न संशया। न हि देहि व्रतां शक्त्या त्यक्तुं कर्माण्यशेषतः। यस्तु कर्म फलत्यागी सत्यागी त्यागीत्य विधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणं फलं भवत्यागिनां प्रीत्य न तु सन्न्यासिना क्वचित्। पश्येतानि महाबाहो कारणानि निबोध मे। सांख्ये कथान्ति प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधं। विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमं। शारीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः। न्यायं वा विपरीतं वा पश्येते तस्य हेतवः। तत्रैव सति कर्तारम् आत्मानं केवलं तु यः पश्यत्तद्बुद्धिस्त्वान्नं पश्यति दुर्मति। यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते। हत्वास्वी स इमान् लोकान् हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। करणं कर्म कर्तेति त्रिविधा कर्म संग्रह। ज्ञानं कर्म च कर्ता च त्रिदैव गुणवेदता। प्रोच्यते गुणसाङ्ख्येन यथावच्छृणुतान्यपि। सर्वभूतेषु येनैकं भावमव्ययमीक्षते। अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकीं। पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तदज्ञानं विदराजसं। यत्सु कृष्णविदे कस्मिन् कार्ये शक्तमहेतुकम्। अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतं। नियतं सङ्गरहितमारोरागद्वेषतः कृतम्। अफलप्रेप्सुना कर्म यत् सात्विकमुच्यते। यत्तु कर्म कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम्। अनुबन्धं क्षयं हिंसामवेक्ष च पौरुषं। मोहादारभ्यते कर्म यत्तामसमुच्यते। मुक्तसंगो न हम्बादी धृत्युत्साह समन्वित। सिद्ध्यो निर्विकार कर्ता सात्विक उच्यते। रागी कर्म फल प्रेप्सुलब्धो हिंसात्मको शुचि। हर्ष शोकान्वित कर्ता राजस परिकीर्तित। अयुक्त प्रकृत स्तब्ध शतो नैष्कतिकोल्लसा। विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धिर्भेदं ददैश्चैव गुणस्तत्र भुजं शृणु। प्रोच्यमानामशेषेण पृथक्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च कार्यकार्यो भयावहे। बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी। यया धर्मं च कार्यं च कार्यमेव च। अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति च मिति या मन्यते तमसावृतं। सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। दत्त्यायया धारयते मनः प्राणेन्द्रिय क्रिया। योगेनाभ्यविचारिण्या धृति सा पार्थ सात्विकी। यया तु धर्म कामार्थान् धृत्या धारयते अर्जुन। प्रसंगेन फलकांक्षी धृति सा पार्थ राजसी। यया स्वप्नं भयं शोकं विषादं मदमेव च विमुञ्चति दुर्मेधा धृति सा पार्थ तामसी। सुखं तदानीं त्रिविधं शृणु मे भर्तर्षभ। अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति। यत्तग्रे विषमेव परमाणे मतौ परमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादम्। विषयेन्द्रियं संयोगाद्यतदग्रे मृतोपमं। परिमाणे विषमिव तत्सुखं राजसं स्मृतं। यदग्रे चानुबन्धे च सुखं मोहनमात्मना। निद्रायास्य प्रमोदां प्रमादोत्थं च तथा तत्तामसमुदामृतम्। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः। सत्यं प्रकृतिजैर्मुक्तिं यदेवि स्यात्त्रिभिर्गुणैः। ब्राह्मण क्षत्रिय विषं शूद्राणां च परन्तप। कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः। समोदमस्तपः शोचं शान्तिरार्जवमेव च। ज्ञानविज्ञानमास्तिक्यं ब्रह्म कर्म ईश्वर भावस्य क्षात्रं कर्म स्वभावजं। कृषि गोरक्ष वाणिज्यं वैश्य कर्म स्वभावजं। परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं। शेषे कर्माण्यभिरतः संसिद्धि लभते नरः। स्वकर्म निरतः संसिद्धिं यथा विन्दति शृणु। यथा प्रवृत्ति भूतानां येन सर्वमिदं ततं। स्वकर्मणा तमव्यचर्य सिद्धिं विन्दन्ति मानव। श्रेयान् स्वधर्मो विगुणो परधर्मः सुनिश्चितः। स्वभावः नियतं कर्म कुर्वन्नाप्नोति किल्बिषं। सहजं कर्म कौन्तेय सदोषमपि न त्यजेत्। सर्वारंभ हि दोषेण धूमेनाग्निरिवावृता। असक्त बुद्धि सर्वत्र जितात्मा विगतस्पृह नैष्कर्म्यं सिद्धिं परमं संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे। समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा विशुद्धया बुद्धया विशुद्धया युक्तो सत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो विदस्य च विरक्तसेवी लागस्वी यद्वाक्कायमानस ध्यानयोग परो नित्यं वैराग्यं समुपासितम् अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्मम शांतो ब्रह्म भूयाय कल्पते। ब्रह्मभूत प्रसन्नात्मा न शोचति न कांक्षति सर्वभूतेषु भूतेषु समा सर्वेषु भूतेषु मद्भक्तिं लभते परं भक्त्या मामभिजानन्ति यावान्यच्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्मण्यान्यपि सदा कुर्वाणो मद्भक्त्यपाश्रय मत्प्रसादात्माप्नोति शाश्वतं पदमव्ययम्। चेतसा सर्वकर्माणि मयि संन्यस्य मत्पर बुद्धियोगमुपाश्रित्य मच्चित्तं सत्यं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात्तरसिषि अथ चेतत्वमहङ्कारं सोच्चर्य विनक्ष्यसि यदहङ्कारमाश्रित्य न योत्स इति मन्यसे मिथ्यैष व्यवसायस्य कृते त्वां मोह नियोक्ष्यसि। स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा नेतुं निश्चिते यन्मोहात् करिष्यस्य वशोऽपि तत्। ईश्वरः सर्वभूतानां हृदये अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि माया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्यसि शाश्वतम्। इत्ते ज्ञानमख्यातं गुह्याद् गुह्यतरं मया भ्रमस्यते तदेशेन यथेच्छसि तथा कुरु। सर्वगुह्य गुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यति दत्तं ते प्रजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुच। इदं ते नातपत्काय न वक्ताय कदाचन न चासूषमे वाच्यं न च मां यो विसूयते। य इमं परमं गुह्यं मद्भक्तेष्वभयास्यति भक्तिं मयि परां कृत्वा मां वेश्यति संशय। न च तस्मान् मनुष्येषु कश्चिन् मे प्रियकर्तमा भविता न च मे तस्मान् धन्यप्रियतरो भुवि। अद्येष्यते च इमं धर्मं संवादमाभावयो ज्ञानयज्ञेन तेनाहं स्थास्यामिति मे मति। श्रद्धावान् सूयस्य शृणुयादपि यो नरः सोऽपि मुक्तः समान् लोकान् प्राप्नुयात् पुण्यकर्मणां। कश्चित् देशच्युतं पार्थ त्वयैकाग्रेण चेतसा कश्चित् ज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय। अर्जुन उवाच नष्टो मोहो स्मृतिर्लब्धा तत्प्रसादान् मया च्युतः स्थितोऽस्मि गतः सन्देहः करिष्ये वचनं तव। सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य महात्मनः संवादमिमं श्रोष्यमद्भुतं रोमहर्षण। व्यासप्रसादाच्छ्रुतवानेतदुह्यमतं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथय स्वयं। राजसंस्मृत्य संस्मृत्य संवादमिदमद्भुतं केशवार्जुनयो पुण्यं हस्यामि च मुहुर्मुहुः। तच्च संस्मृत्य च धर्मस्य रूपमत्यद्भुतं हरे विस्मयो मे महान् राजर्षिन् हस्यामि च पुनः पुनः। यत्र योगेश्वरो कृष्णो यत्र पार्थो धनुर्धर तत्र श्री विजयो भूतिर्ध्रुवा। स्वामी स्तुतियों की रानी, ओम जय भगवत गीते। दया सुधा बरसावनी, मातु कृपा की जय, मैया मातु कृपा की जय। हरिपद प्रेम दान कर अपनों कर लीजय, ओम जय भगवत गीते। बोलिए माँ के बिहारी लाल की जय। सब लोग बोले ध्यान से, श्यावर रामचंद्र भगवान की जय। अभी आपने हमारे श्री लवदेव जी चतुर्वेदी जी के द्वारा श्रीमद् भगवत गीता जी का पाठ श्रवण किया। आप लोग अखबार पर तुलसी रखें और 1000 नाम से तुलसी चढ़ाई जाएगी, तो एक दोना में एक एक तुलसी चढ़ाते रहें। जब 1000 नाम पूरे हो जाए तब ला करके यहाँ भागवत जी पर चढ़ाएंगे। ओम सच्चिदानंद रूपाय विश्वोत्पत्त्यादि हेतवे तापत्रय विनाशाय श्री कृष्णाय वयं नमः। ध्येयं सदा परिभवग्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वंदे महापुरुषते चरणारविन्दम्। अखण्डमण्डलाकारं व्याप्तं येन चरात्मकं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। मनोजवं मारुतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। इसको रख दीजिए। श्रीरामदूतं शरणं प्रपद्ये। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवामि सहितं नमामि। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर्वाजुहाव पुत्रेति तन्मयतया तर्वोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोष्मि। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यास ततो जयमुदीरयते। दो बार भगवत नाम लीजिए। श्रीमन्नारायण नारायण नारायण श्रीमन् नारायण श्रीमन्नारायण नारायण। बोलिए श्रीमन्नारायण नारायण नारायण श्रीमन नारायण भगवान की जय। आपस में बात नहीं करेंगे। नमः शब्द का उच्चारण करके भगवान को तुलसी अर्पण करेंगे। भगवान के 1000 नाम हम उच्चारण करेंगे। मन में संकल्प करिए, बोलिए ओम अश्य श्री नारायण देवता क्लीं बीजम श्री नारायण कृपा प्रसाद सिद्ध्यर्थ श्रीमद् भागवत वांगमयी मूर्ति भगवान नारायणस्य तस्योपरि तुलसी नारायण सहस्रनाम नाम द्वारा महम करिष्ये। चढ़ाइए। अब मैं बोलूं एक एक करके। ओम विष्णवे नमः, नमः जरूर बोलेंगे। ओम विष्णवे नमः, ओम वषट्कराय नमः, ओम भूत भव्य प्रभवे नमः, ओम भूतकृते नमः। सभी नमः बोले तभी फल मिलेगा। ओम भूत भृते नमः, ओम भावाय नमः, ओम भूतात्मने नमः, ओम भूत भावनाय नमः, ओम भूतात्मने नमः, ओम परमात्मने नमः, ओम मुक्तानां परमागतये नमः, ओम अव्याय नमः, ओम पुरुषाय नमः, ओम साक्षिणे नमः, ओम स्वाहा नमः, ओम क्षेत्राय नमः, ओम क्षेत्रज्ञाय नमः, ओम अक्षराय नमः, ओम योगाय नमः, ओम योग विधानेत्रे नमः, ओम प्रधान पुरुषेश्वराय नमः, ओम नारसिंहाय नमः, ओम वपुषे नमः, ओम श्रीमते नमः, ओम केशवाय नमः, ओम पुरुषोत्तमाय नमः, ओम सर्वस्मै नमः, ओम सर्वाय नमः, ओम शिवाय नमः, ओम स्थाणवे नमः, ओम भूतादय नमः, ओम अनिधेव्ययाय नमः, ओम शंभवाय नमः, ओम भावनाय नमः, ओम भर्त्रे नमः, ओम प्रभुवाय नमः, ओम प्रभुवे नमः, ओम ईश्वराय नमः, ओम स्वयंभुवे नमः, ओम शंभवे नमः, ओम आदित्याय नमः, ओम पुष्कराक्षाय नमः, ओम महाश्वनाय नमः, ओम अनादिनिधनाय नमः, ओम धात्रे नमः, ओम विधात्रे नमः, ओम धातृत्वाय नमः, ओम अप्रमेयाय नमः, ओम ऋषिकेशाय नमः, ओम पद्मनाभाय नमः, ओम अमर प्रभुवे नमः, ओम विश्वकर्मणे नमः, ओम मनवे नमः, ओम पृष्ठे नमः, ओम इष्टविष्टाय नमः, ओम इष्टविरोध्रुवाय नमः, ओम अग्रहाय नमः, ओम शाश्वताय नमः, ओम कृष्णाय नमः, ओम लोहिताक्षाय नमः, ओम प्रदर्पणाय नमः, ओम प्रभूताय नमः, ओम त्रिककुद्धाम्ने नमः, ओम पवित्राय नमः, ओम मंगलाय परस्मै नमः, ओम ईशानाय नमः, ओम प्राणदाय नमः, ओम प्राणाय नमः, ओम ज्येष्ठाय नमः, ओम श्रेष्ठाय नमः, ओम प्रजापतये नमः, ओम हिरण्यगर्भाय नमः, ओम भूगर्भाय नमः, ओम माधवाय नमः, ओम मधुसूदनाय नमः, ओम ईश्वराय नमः, ओम विक्रमणे नमः, ओम धन्वदिने नमः, ओम मेधाविने नमः, विक्रमाय नमः, ओम क्रमाय नमः, ओम अनुत्तमाय नमः, ओम दुराधर्षाय नमः, ओम कृतज्ञाय नमः, ओम कृतै नमः, ओम आत्मवते नमः, ओम सुरेशाय नमः, ओम शरणाय नमः, ओम शर्मणे नमः, ओम विश्वरेत्से नमः, ओम प्रजाभयाय नमः, ओम अहे नमः, ओम संवत्सराय नमः, ओम व्यालाय नमः, ओम प्रत्याय नमः, ओम सर्वदर्शनाय नमः, ओम अजाय नमः, ओम सर्वेश्वराय नमः, ओम सिद्धाय नमः, ओम सिद्धे नमः, ओम सर्वादय नमः, ओम अच्युताय नमः, ओम वृषाकपये नमः, ओम अमेयात्मने नमः, ओम सर्वयोनिमिने स्मृताय नमः, ओम वशवे नमः, ओम वशमनसे नमः, सत्याय नमः, ओम शमात्मने नमः, ओम संविताय नमः, ओम शमायाय नमः, ओम अमोघाय नमः, ओम पुंडरीकाक्षाय नमः, ओम बृहत्कर्मणे नमः, ओम वृषाकृतये नमः। ओम रुद्राय नमः। ओम बहुशिरसे नमः। ओम बभ्रवे नमः। ओम विश्योनये नमः। ओम शुचिस्रवसे नमः। ओम अमृताय नमः। ओम शास्त्रस्थाणवे नमः। ओम वरारोहाय नमः। ओम महातपसे नमः। शर्गाय नमः। ओम सर्वविद्वानवे नमः। ओम विश्वक्सेनाय नमः। ओम जनार्दनाय नमः। ओम वेदाय नमः। ओम वेदविदे नमः। ओम अभ्यंगाय नमः। ओम वेदांगाय नमः। ओम वेदविदे नमः। ओम कवये नमः। ओम लोकाध्यक्षाय नमः। दुरारध्यक्षाय नमः। ओम धर्माध्यक्षाय नमः। ओम कृताकृताय नमः। ओम चतुरात्मने नमः। ओम चतुर्व्यूहाय नमः। ओम चतुर्दृष्टाय नमः। ओम चतुर्भुजाय नमः। ओम भ्राजष्णवे नमः। ओम भोजनाय नमः। ओम भोक्त्रे नमः। ओम सहिष्णुवे नमः। ओम जगदादिजाय नमः। ओम अनघाय नमः। ओम विजयाय नमः। ओम जेत्राय नमः। ओम विश्योनये नमः। ओम पुनर्वसुवे नमः। ओम उपेन्द्राय नमः। ओम वामनाय नमः। ओम प्रांशवे नमः। ओम अमोघाय नमः। ओम शुचये नमः। ओम ऊर्जिताय नमः। ओम अतीन्द्राय नमः। ओम संग्रहाय नमः। ओम सर्गाय नमः। ओम घृतात्मने नमः। ओम नियमस्वाय नमः। ओम यमाय नमः। ओम विद्याय नमः। ओम वैद्याय नमः। ओम सदा योगिने नमः। ओम वीरध्वने नमः। माधवाय नमः। ओम माधवे नमः। तीन्द्राय नमः। ओम महामायाय नमः। ओम महोत्साय नमः। ओम महाबलाय नमः। ओम महाबुद्धये नमः। ओम महावीर्याय नमः। ओम महाशक्तये नमः। ओम महाधितये नमः। ओम निर्देश्यापप्से नमः। ओम श्रीमते नमः। ओम अमेयात्मने नमः। ओम महाधृतशे नमः। ओम महेश्वराय नमः। ओम महाभर्ते नमः। ओम श्रीनिवासाय नमः। शतांगतये नमः। ओम अनिरुद्धाय नमः। ओम सुरानंदाय नमः। नमः बोलिए सब, शांत न हो। ओम योग निधे नमः। ओम गोविंदास्पतये नमः। ओम मरीचे नमः। ओम दमनाय नमः। बिना नमः बोले तुलसी वर्षा का फल नहीं मिलेगा, इसलिए नमः शब्द का उच्चारण जो भी तुलसी चढ़ा रहे हैं सब करें। हंसाय नमः। ओम सुपर्णाय नमः। ओम भुजगोत्तमाय नमः। ओम हिरण्यनाभाय नमः। ओम सुपतसे नमः। ओम पद्मनाभाय नमः। ओम प्रजापतये नमः। ओम अप्रदेवे नमः। ओम सर्वदृशे नमः। ओम सिंहाय नमः। ओम संघात्रे नमः। ओम संगिमते नमः। ओम स्थिराय नमः। ओम अजाय नमः। ओम दुर्मर्षणाय नमः। ओम शास्त्रे नमः। ओम विश्रुतात्मने नमः। ओम सुरारिग्ने नमः। ओम गुरुवे नमः। ओम गुरुतमाय नमः। ओम धामने नमः। ओम सत्याय नमः। ओम सत्यपराक्रमाय नमः। ओम निमिषाय नमः। ओम अनिनिमिषाय नमः। ओम सृगुणे नमः। ओम वाचस्पते नमः। ओम उदाराधिये नमः। ओम अग्रणे नमः। ओम ग्रामणे नमः। ओम श्रीमते नमः। नमः बोलिए। ओम न्यायाय नमः। ओम नेत्रे नमः। ओम समीरणाय नमः। ओम सहस्रमूर्णे नमः। ओम विश्वात्मने नमः। ओम सहस्रक्षाय नमः। ओम सहस्रपदे नमः। ओम आवर्तनाय नमः। ओम निवृत्तात्मने नमः। ओम संवृताय नमः। ओम संप्रवर्तनाय नमः। ओम अहं संवर्तकाय नमः। ओम वहै नमः। ओम अनिलाय नमः। ओम धरणीधराय नमः। ओम सुरप्रसादाय नमः। यहाँ नमः बोलेंगे और जब आहुति देंगे तो स्वाहा जरूर बोलेंगे, नहीं तो आहुति नहीं लगेगी और नमः बिना तुलसी वर्षा नहीं होगी। ओम प्रसन्नात्मने नमः, ओम विश्वघृषे नमः, ओम विश्वभुजे नमः, ओम विभुवे नमः, ओम सत्कर्ते नमः, ओम सत्कृताय नमः, ओम साधवे नमः, ओम जन्नवे नमः, ओम नारायणाय नमः, ओम नराय नमः, ओम संख्येयाय नमः, ओम अप्रमेयात्मने नमः, ओम विशिष्टाय नमः, ओम शिष्टकृते नमः, ओम शुचे नमः, ओम शुद्धताय नमः, ओम सिद्धिसंकल्पाय नमः, ओम सिद्धिदाय नमः, ओम सिद्धिसाधनाय नमः, ओम वृषाहिणे नमः, ओम वृषभाय नमः, ओम विष्णुवे नमः, ओम बृहस्पर्वणे नमः, ओम वृषोदराय नमः, ओम वर्धनाय नमः, ओम वर्धमानाय नमः, ओम विविक्ताय नमः, ओम सुसागराय नमः, ओम शुभजाय नमः, ओम दुर्धराय नमः, ओम वाग्मने नमः, ओम महेंद्राय नमः, ओम वसुदाय नमः, वरे नमः, ओम नेकरूपाय नमः, ओम महद्रूपाय नमः, ओम सिद्धिष्टाय नमः, ओम प्रकाशनाय नमः, ओम ओजस्तेभ्यो धृतधराय नमः, ओम प्रकाशमने नमः, ओम प्रतापनाय नमः, ओम वृद्धाय नमः, ओम स्पष्टाक्षराय नमः, ओम मंत्राय नमः, ओम चंद्रशय नमः, ओम भास्करधुते नमः, ओम अमृतांशधवाय नमः। ओम मानवे नमः, ओम शशबिंदवे नमः, ओम सुरेश्वराय नमः, ओम औषधाय नमः, ओम जगत्सेतवे नमः, ओम सत्यधर्म पराक्रमाय नमः, ओम भूतभव्ये भवन्नाथाय नमः, ओम पवनाय नमः, पावनाय नमः, ओम अनलाय नमः, ओम कामग्ने नमः, ओम कामकृते नमः, ओम कांताय नमः, ओम कामाय नमः, ओम कामप्रदाय नमः, ओम प्रभुवे नमः, ओम युगलादकृते नमः, ओम युगवर्ताय नमः, ओम नेकमाय नमः, ओम महानाशनाय नमः, ओम अदत्स्याय नमः, ओम अव्यक्त रूपाय नमः, ओम सहस्रजिते नमः, ओम अनंतजिते नमः, ओम इष्टाय नमः, ओम विशिष्टाय नमः, ओम शिष्टाय नमः, ओम शिखंडने नमः, ओम नहुषाय नमः, ओम वृषाय नमः, ओम क्रोधग्ने नमः, ओम कोत्कृते नमः, ओम विश्वाहवे नमः, ओम महीधराय नमः, ओम अच्युताय नमः, ओम प्रथिताय नमः, ओम प्राणाय नमः, ओम प्राणदाय नमः, ओम बाष्पानुजाय नमः, ओम अपानिदहे नमः, ओम अधिष्ठिनाय नमः, अप्रमत्ताय नमः, ओम प्रतिष्ठिताय नमः, ओम स्कंदाय नमः, ओम स्कंधाय नमः, ओम धुर्याय नमः, ओम वरदाय नमः, ओम वायुवाहनाय नमः, ओम वासुदेवाय नमः, ओम बृहद्भानवे नमः, ओम आदिदेवाय नमः, ओम पुरंदराय नमः, अशोकाय नमः, ओम तारणाय नमः, ओम ताराय नमः, ओम शूराय नमः, ओम शौर्याय नमः, ओम जनेश्वराय नमः, ओम अनुकूलाय नमः, ओम शताव्रताय नमः, ओम पद्मने स्वाहा नमः, ओम पद्मनिवेक्षणाय नमः, ओम पद्मनाभाय नमः, ओम अरविंदक्षाय नमः, ओम पद्मगर्भाय नमः, शरीरभृते नमः, ओम हृदय नमः, ओम वृद्धाय नमः, ओम वृद्धात्मने नमः, ओम महाक्षाय नमः, ओम गरुड़ध्वजाय नमः, ओम अतुलाय नमः, ओम शर्वाय नमः, भीमाय नमः, ओम समयज्ञाय नमः, ओम हवीर हरे नमः, ओम सर्वलक्षणाय नमः, ओम लक्ष्मीपतये नमः, ओम शमतिंजाय नमः, ओम वीक्षराय नमः, ओम रोहिताय नमः, मार्गाय नमः, ओम हेतवे नमः, ओम दामोदराय नमः। ओम शाहाय नमः, ओम महीधराय नमः, ओम महाभागाय नमः, ओम वेगवते नमः, ओम अमित्सनाय नमः, ओम उद्धवाय नमः, ओम शोभणाय नमः, ओम देवाय नमः, ओम श्री गर्भाय नमः, ओम परमेश्वराय नमः, ओम कारणाय नमः, ओम कारणाय नमः, ओम कर्त्रे नमः, ओम विकर्त्रे नमः, ओम गहनाय नमः, ओम गुहाय नमः, ओम व्यवसाय नमः, ओम व्यवस्थानाय नमः, ओम संस्थानाय नमः, ओम स्थानदाय नमः, ओम ध्रुवाय नमः, ओम परद्धय नमः, ओम परस्पृष्टाय नमः, ओम तुष्टाय नमः, ओम पुष्टाय नमः, ओम समीक्षणाय नमः, ओम रामाय नमः, ओम विरामाय नमः, ओम विरजाय नमः, ओम सामार्गाय नमः, ओम नेत्राय नमः, ओम न्यायाय नमः, अन्यायाय नमः, ओम वीराय नमः, ओम शक्तिमतां नमः, श्रेष्ठाय नमः, ओम धर्माय नमः, ओम धर्म विदुत्तमाय नमः, ओम वैकुंठाय नमः, ओम पुरुषाय नमः, ओम प्राणाय नमः, ओम प्राणदाय नमः, ओम प्रणवाय नमः, ओम पृथ्वी नमः, ओम हिरण्यगर्भाय नमः, ओम शत्रुघ्नाय नमः, ओम व्याप्ताय नमः, ओम व्यायवे नमः, ओम अधोक्षजाय नमः, ओम ऋत्वे नमः, ओम सुदर्शनाय नमः, ओम कालाय नमः, ओम परमेष्ठिने नमः, ओम परिग्रहाय नमः, ओम उग्राय नमः, ओम संवत्सराय नमः, ओम दक्षाय नमः, ओम विश्रामाय नमः। नमः बंद मत करिए, नमः बोलिए। ओम स्थावरणाय नमः, ओम प्रमाणाय नमः, ओम वीरमप्याय नमः, ओम अर्थाय नमः, अनर्थाय नमः, ओम महाकोशाय नमः, महाभोगाय नमः, ओम महाधनाय नमः, ओम अनिर्विष्णाय नमः, ओम इष्टविष्टाय नमः, ओम अभुवे नमः, ओम धर्मयूयाय नमः, महामखाय नमः, ओम नक्षत्रनेमे नमः, ओम नक्षत्रणे नमः, ओम क्षमाय नमः, ओम क्षामाय नमः, ओम समीहनाय नमः, ओम यज्ञाय नमः, ओम ईज्याय नमः, ओम महेज्याय नमः, ओम क्रतवे नमः, ओम शत्राय नमः, ओम शतांगतये नमः, ओम सर्वदर्शिने नमः, ओम विमुक्तामने नमः, ओम सर्वज्ञाय नमः, ओम ज्ञानोत्तमाय नमः, ओम सुप्रताय नमः, ओम सुमुखाय नमः, ओम सूक्ष्माय नमः, ओम सुघोषाय नमः, ओम सुखदाय नमः, ओम हृदय नमः, ओम मनोहराय नमः, ओम जित्रोधाय नमः, ओम वीरवाहवे नमः, ओम विदारणाय नमः, ओम स्थापनाय नमः, ओम षोडशाय नमः, ओम व्यापने नमः, ओम नैकात्मने नमः, ओम नैकर्मकृते नमः, ओम वत्सराय नमः, ओम वत्सलाय नमः, ओम वत्सने नमः, ओम रत्नगर्भाय नमः, ओम धनेश्वराय नमः, ओम धर्मगुप्तये नमः, ओम धर्मकृते नमः, ओम धर्मणे नमः, ओम सर्वेश्याय सतेश्याय नमः, ओम असतेश्याय नमः, ओम क्षराय नमः, ओम अक्षराय नमः, ओम अभिज्ञात्रे नमः, ओम त्रिशाम्ने नमः। ओम सहस्रासवे नमः, ओम विधात्रे नमः, ओम प्रतक्षणाय नमः, ओम गर्भस्थनमये नमः, ओम सत्वस्थाय नमः, सिंहाय नमः, ओम भूतमहेश्वराय नमः, ओम आदिदेवाय नमः, ओम महादेवाय नमः, ओम देवेशाय नमः, ओम देवप्रद नमः, ओम गुरुवे नमः, ओम उत्तराय नमः, ओम गोपतये नमः, ओम गोत्रे नमः, ओम ज्ञानगम्याय नमः, ओम पुरातनाय नमः, ओम शरीरभूतव्रते नमः, ओम भोक्त्रे नमः, ओम कपीन्द्राय नमः, ओम भूर्दक्षिणाय नमः, ओम सोमपाय नमः, अमृतपाय देवाय नमः। ओम सोमाय नमः। ओम पुरजिते नमः। ओम पुरुषोत्तमाय नमः। ओम विनयाय नमः। ओम जयाय नमः। ओम सत्यसंधाय नमः। ओम दाशार्हाय नमः। ओम शात्वतां नमः। ओम जीवाय नमः। ओम विनीता साक्षिणे नमः। ओम मुकुंदाय नमः। अमित विक्रमाय नमः। ओम अम्भोनिधये नमः। ओम अनंतात्मने नमः। ओम महोदधिशाय नमः। ओम अंतकाय नमः। ओम अजाय नमः। ओम महारहाय नमः। ओम स्वाभाव्याय नमः। ओम जितामित्राय नमः। ओम प्रमोदनाय नमः। ओम आनंदाय नमः। ओम नंदनाय नमः। ओम नंदाय नमः। ओम सत्यधर्मणे नमः। ओम त्रिविक्रमाय नमः। ओम महर्षि कपिलाचार्याय नमः। ओम कृतज्ञाय नमः। ओम मेदनीपतये नमः। ओम त्रिपदाय नमः। नमः बोलिए। ओम त्रिदशाध्यक्षाय नमः। महासंगाय नमः। ओम कृतांकृते नमः। ओम महावाराहाय नमः। ओम गोविंदाय नमः। ओम सुषेणाय नमः। ओम कनकांगदिने नमः। ओम गुहायाय नमः। गंभीराय नमः। ओम गहनाय नमः। ओम गुप्ताय नमः। ओम चक्र गदाधराय नमः। ओम वेदसे स्वाहा। ओम स्वांगाय नमः। ओम अजिताय नमः। ओम कृष्णाय नमः। ओम दड़ाय नमः। संकर्षणाय नमः। ओम अच्युताय नमः। ओम वरुणाय नमः। ओम वारुणाय नमः। ओम वृक्षाय नमः। ओम पुष्कराक्षाय नमः। ओम महामन नमः। ओम भगवते नमः। ओम भगत्वने नमः। अनाधिने नमः। ओम वनमालिने नमः। ओम हलायुधाय नमः। ओम आदित्याय नमः। ओम ज्योतिरादित्याय नमः। ओम शैष्णवे नमः। ओम पति सत्माय नमः। ओम सुधन्वने नमः। ओम खंडस्पशै नमः। ओम दारुणेश्वाय नमः। ओम द्रविणप्रदाय नमः। ओम विवस्पृशै नमः। ओम सर्गदिव्यासाय नमः। ओम वाचस्पतये नमः। अयोनिजाय नमः। ओम त्रिसात्मने नमः। ओम श्यामगाय नमः। ओम श्यामाय नमः। ओम निर्वाणाय नमः। ओम भीष्याय नमः। ओम विष्ये नमः। ओम सत्यासत्कृते नमः। ओम शमाय नमः। ओम शांताय नमः। ओम निष्ठा शांतपरायणाय नमः। ओम शुभांगाय नमः। ओम शांतिदाय नमः। ओम सृष्टि नमः। ओम कुमुदाय नमः। ओम कुबलेशाय नमः। ओम गोहिताय नमः। ओम गोपतये नमः। ओम गोत्रे नमः। ओम वृषभाक्षाय नमः। ओम वृषप्रियाय नमः। ओम अनिवर्तने नमः। निवृत्तात्मने नमः। ओम संक्षिप्त्रे नमः। ओम क्षेमकृते नमः। ओम शिवाय नमः। ओम श्री बक्षसे नमः। ओम श्रीवासाय नमः। ओम श्रीपतये नमः। ओम श्रीमतांबराय नमः। ओम श्रीराय नमः। श्रीशाय नमः। ओम श्रीनिवासाय नमः। ओम निधये नमः। ओम श्री विभुनाय नमः। ओम धराय नमः। ओम कराय नमः। ओम श्रेयसे नमः। ओम श्रीमते नमः। लोकत्रयासाय नमः। ओम स्वक्षराय नमः। ओम संगाय नमः। ओम शतानंदाय नमः। ओम नंदने नमः। ओम ज्योतिर्गणेशाय नमः। ओम विजितात्मने नमः। ओम विधेयात्मने नमः। कीर्तये नमः। ओम छिन्न संशाय नमः। उदीर्णाय नमः। ओम सर्वचक्षुषे नमः। ओम अनीशाय नमः। ओम स्वास्थ्यक्षराय नमः। ओम भूषयाय नमः। भूषणाय नमः। ओम भूतये नमः। ओम शोकाय नमः। ओम शोकनाशनाय नमः। अर्चिस्मते नमः। नमः बोलिए। अर्चिताय नमः। ओम कुंभाय नमः। ओम शुद्धात्मने नमः। शोधनाय नमः। ओम रुद्धाय नमः। ओम प्रकृताय नमः। ओम प्रद्युम्नाय नमः। अमित विक्रमाय नमः। ओम कालनेवने नमः। ओम वीराय नमः। ओम शौर्य नमः। ओम सूर्यनेश्वराय नमः। ओम त्रिलोकात्मने नमः। ओम त्रिलोकेशाय नमः। ओम केशवाय नमः। ओम कुशग्ने नमः। ओम हरे नमः। ओम कामदेवाय नमः। ओम कामपालाय नमः। ओम कामने नमः। ओम कांताय नमः। ओम कृतागमाय नमः। ओम नृदेश वपुषे नमः। ओम विष्णवे नमः। ओम वीराय नमः। ओम अनंताय नमः। ओम धनंजयाय नमः। ओम ब्रह्मण्याय नमः। ओम ब्रह्मकते नमः। ओम ब्रह्मणे नमः। ओम ब्राह्मणे नमः। ओम ब्रह्मविदर्णाय नमः। ओम ब्रह्मविदे नमः। ओम ब्राह्मणाय नमः। ओम ब्रह्मणे नमः। ओम ब्रह्मज्ञाय नमः। ओम ब्राह्मण प्रियाय नमः। ओम महाक्रमाय नमः। ओम महाकर्मणे नमः। ओम महातेजसे नमः। ओम महामहोरगाय नमः। ओम महाकृत्वे नमः। ओम महायज्ञने नमः। महायज्ञाय नमः। ओम महाविषय नमः। ओम स्तव्याय नमः। प्रियाय नमः। ओम स्तोत्र्याय नमः। ओम स्तुतये नमः। ओम स्तोत्रे नमः। ओम रणप्रियाय नमः। ओम पूर्णाय नमः। पूरित्रे नमः। ओम पुण्याय नमः। ओम पुण्यकीर्तये नमः। नामयाय नमः। ओम मनोजवाय नमः। ओम तीर्थकराय नमः। ओम वसुरेत्से नमः। ओम पशुप्रदाय नमः। ओम वासुप्रदाय नमः। ओम वासुदेवाय नमः। ओम वशवे नमः। ओम वसुमनसे नमः। ओम हंसे नमः। ओम सत्कते नमः। ओम सत्कते नमः। ओम सत्ताय नमः। सद्भूताय नमः। ओम सत्पराणाय नमः। ओम सूरसेनाय नमः। ओम यदुश्रेष्ठाय नमः। ओम शन्निवासाय नमः। ओम श्यामुनाय नमः। ओम भूतावासाय नमः। ओम वासुदेवाय नमः। ओम सर्वशून्याय नमः। ओम अनलाय नमः। ओम दर्पग्ने नमः। ओम दर्पदाय नमः। ओम दत्ताय नमः। ओम दुराधराय नमः। अपराजिताय नमः। ओम विश्वमूर्ते नमः। महामूर्ते नमः। दीप्तमूर्ते नमः। अमूर्तमते नमः। अनेकमूर्ते नमः। ओम अव्यक्ताय नमः। ओम सत्मूर्ते नमः। ओम सतान्नाय नमः। ओम नेकाय नमः। ओम शवाय नमः। ओम काय नमः। ओम कृष्मय नमः। ओम यश्मय नमः। ओम तरस्मय नमः। ओम पदनुमुक्ताय नमः। ओम लोकबंधवे नमः। ओम लोकनाथाय नमः। ओम माधवाय नमः। ओम भक्तवत्सलाय नमः। ओम सुवर्णाय नमः। हेमंगाय नमः। ओम बरंगाय नमः। ओम चंदनागंधने नमः। ओम वीरग्ने नमः। ओम भीष्माय नमः। ओम शून्याय नमः। ओम घृताशिषे नमः। ओम अचलाय नमः। ओम चलाय नमः। ओम अमानने नमः। मानदाय नमः। ओम मान्याय नमः। ओम व्यग्राय नमः। ओम चतुर्गतये नमः। ओम चतुरात्मने। ओम चतुर्गतये नमः। ओम चतुरात्मने। ओम दुर्लभाय नमः। ओम दुर्गमाय नमः। ओम दुर्गाय नमः। ओम दुरावासाय नमः। दुरारग्ने नमः। ओम शुभांगाय नमः। लोकसारंगाय नमः। ओम शुतंतवे नमः। ओम तंतुवर्धन। ओम उद्भवाय नमः। ओम सुंदराय नमः। नमः बोलिए। ओम सुदाय नमः। ओम रत्नाभाय नमः। ओम सुलोचनाय नमः। ओम अर्काय नमः। ओम वासनाय नमः। रंगणे नमः। ओम। अनंताय नमः। ओम सर्वजने नमः। ओम सुवर्ण विद्वे नमः। ओम अक्षोभ्याय नमः। ओम सर्वभागीश्वरेश्वराय नमः। ओम महादाय नमः। ओम महागर्ताय नमः। ओम महाभूताय नमः। ओम महानिधे नमः। ओम कुमुदाय नमः। ओम कुंदराय नमः। ओम कुदाय नमः। ओम पर्जन्याय नमः। ओम पावनाय नमः। ओम पेशलाय नमः। ओम दक्षाय नमः। ओम दक्षिणाय नमः। ओम क्षणावराय नमः। ओम विद्युत्माय नमः। ओम वीतभयाय नमः। ओम पुण्य श्रवण कीर्तिनाय नमः। ओम उत्तराय नमः। ओम दुष्कृतै नमः। ओम पुण्याय नमः। ओम दुःस्वप्ननाशनाय नमः। ओम वीरध्वने नमः। ओम रक्षणाय नमः। संताय नमः। ओम जीवनाय नमः। ओम परिवस्थिताय नमः। ओम अनंत रूपाय नमः। अनंत श्रुते नमः। ओम जितमन्यवे नमः। ओम भयापहाय नमः। ओम चतुस्राय नमः। ओम गभीरात्मने नमः। ओम विदिशाय नमः। ओम व्यादिशाय नमः। ओम दिशाय नमः। अनादय नमः। ओम भुवे नमः। ओम भुवलक्ष्मै नमः। ओम सुचीराय नमः। ओम रंगदाय नमः। ओम जन्नाय नमः। जन जन्मादय नमः। भीमाय नमः। भीम पराक्रमाय नमः। आधार निलयाय नमः। ओम धात्रे नमः। ओम पुष्पहासाय नमः। ओम प्रजागराय नमः। ओम ऊर्ध्वगाय नमः। ओम सत्पथाचाराय नमः। ओम प्राणदाय नमः। ओम प्रणवाय नमः। ओम प्राणाय नमः। ओम प्रमाणाय नमः। ओम प्राणनिलयाय नमः। ओम प्राणभते नमः। ओम प्राणजीवनाय नमः। ओम तत्वाय नमः। ओम तत्वविदे नमः। ओम एकात्मने नमः। ओम जन्म मृत्यु जरातिगाय नमः। ओम भूर्भुवस्वत्तरे नमः। ओम ताराय नमः। ओम शवित्रे नमः। ओम प्रपितामहाय नमः। ओम यज्ञाय नमः। ओम यज्ञपतये नमः। ओम यज्ञने नमः। ओम यज्ञांगाय नमः। ओम यज्ञवाहनाय नमः। ओम यज्ञभृते नमः। ओम यज्ञकृते नमः। ओम यज्ञने नमः। ओम यज्ञभुजे नमः। ओम यज्ञसाधनाय नमः। ओम यज्ञांतकृते नमः। ओम यज्ञगुह्याय नमः। ओम अन्नाय नमः। ओम अन्नादाय नमः। ओम आत्मयोने नमः। ओम स्वयं जाताय नमः। वैखानाय नमः। ओम शामगायनाय नमः। ओम देवकी नंदनाय नमः। ओम राष्ट्रे नमः। ओम क्षितीशाय नमः। ओम पापनाशाय नमः। ओम शंखव्रते नमः। ओम नंदग्ने नमः। ओम चंक्रमणे नमः। ओम शारंगधन्वने नमः। ओम गदाधराय नमः। ओम रथांगणे नमः। ओम अक्षोभ्याय नमः। ओम सर्वप्रहणायुधाय नमः। ओम श्री विष्णवे नमः। ओम श्री परविष्णवे नमः। ओम श्री महाविष्णवे नमः। इति विष्णु सहस्रनाम संपूर्ण। अब अपने अपने तुलसी को ला करके भागवत जी पर चढ़ा दें और प्रसाद में तुलसी लेते जाएं। आइए आइए, चलिए आप भी प्रसाद लीजिए और उसे चढ़ा दीजिए जो आपके पास है। चलिए आइए, रास्ता छोड़ दे, रास्ते में से तुलसी पैर में नहाए, यहाँ चढ़ा देंगे। ये लीजिए, चलिए आइए, जय सीता। नीचे रख दीजिएगा, तुलसी को ऊपर डाल दीजिए, बाकी पुस्तक पैर में न आए। आइए। आइए आइए, चढ़ाते जाए। हाँ, बोलो श्री राम जय राम जय राम जय जय राम, श्री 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 राम जय जय राम, आइए। श्री राम जय जय राम, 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 सीताराम जय सीताराम, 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 राधे श्याम जय राधे श्याम, राधे श्याम जय राधे श्याम, सीताराम जय सीताराम, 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 सीताराम सीताराम, सीताराम सीताराम, सीताराम जय सीताराम, सीताराम जय सीताराम। राधे श्याम जय राधे श्याम, राधे श्याम जय राधे श्याम, राधे श्याम जय राधे श्याम, राधे श्याम जय राधे श्याम। सीताराम जय सीताराम, सीताराम जय सीताराम, सीताराम जय सीताराम। राधे श्याम जय राधे श्याम, श्री राम जय जय राम, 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 श्री राम जय जय राम। सीताराम जय सीताराम, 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 सीताराम जय सीताराम। राधे श्याम जय राधे श्याम, राधे श्याम जय राधे श्याम, सीताराम जय सीताराम, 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 सीताराम जय सीताराम। राधे श्याम जय राधे श्याम, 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 सीताराम जय सीताराम, श्री राम जय जय राम, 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 श्री राम। जय राम, सीता राम जय सीता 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 राम। वहां जाइए। मुख्य यजमान एक जना यहाँ सफाई करता रहे, बाकी हवन पर जाइए। हवन प्रारंभ होगा। बालाजी तरफ। बस तक लग करो, दक्षिणा अलग करो, बाहर से इन अंदर रखिए, ध्यान से देखो। आइए, हाँ, चलिए। आइए, चलिए। मुख्य यजमान और कुछ लोग हवन के पास पहुंचे, आचार्य जी के पास। हवन कार्य प्रारंभ होगा और हवन में स्वाहा अवश्य बोलेंगे, बिना स्वाहा कोई भी आहुति नहीं देंगे। कुछ लोग कुंडी के पास बैठेंगे, बाकी दोनों में आहुति छोड़ के इकट्ठी आहुति बाद में छोड़ दी जाएगी। पैर में नहीं है। आइए, यहाँ चढ़ा दो। ये वहाँ तक माइक पहुँच जाएगा, नहीं पहुँचेगा? तो एक दो माइक वहाँ दे दो। माइक लगा दो हवन पर आ रहे हैं। जदायुः शतमिन्नु शरदो हन्ति देवात्रारुद्राजरसंतनूनां भवन्ति मानो हयारी खतायुगन्तोः अदितिदेवरतिरन्तरमदितो माता सपिता सपुत्रः स्वे देवादिति पञ्चजनायुजातमजुजतं वाद्यौहौ शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिः देवाः शान्तिः शान्तिः सर्वगुण शान्तिः शान्तिः। चलो। हरिः ओं ब्रह्मज्ञानं प्रथमं पुरस्तादुसीमचासुरुचो when आवह सपुण्यस्य विष्टः सतस्य योनिमसतश्च। ओम नमस्ते रुद्रामण्डवा उतो तैखवे नमः बाहुव्यामुकुते नमः जागृता शिवा तनूर्घोरा पापुकासिनी तया नस्तन्वा सन्तमया गिरिसन्ता विचाकसीत्यवृद्ध्यां रुद्रणे नमः ध्यानार्थे चतुष्टानि समर्पयामि। हरिः ओं मा इदं विष्णु विचक्रमे त्रेधा निदधे पदं मा समूढं स्यापकं सुरेष्वाप्यवृद्धियां विष्णवे नमः ध्यानार्थे चतुष्टानि समर्पयामि। ओं योन्यै नमः ध्यानार्थे चतुष्टानि समर्पयामि। वेदाय नमः ध्यानार्थे चतुष्टानि समर्पयामि। वेदाय नमः ध्यानार्थे चतुष्टानि समर्पयामि। सामवेदाय नमः ध्यानार्थे चतुष्टानि समर्पयामि। ओम दक्षिणाथर्वेदाय नमः ध्यानार्थे चतुष्टानि समर्पयामि। ओम पाद्योपाद्यहस्ते अर्घ्यमुखे आत्मनीयं सर्वाङ्गे स्नानीयं जलं समर्पयामि। जो भी हवन करें उनके तिलक और कलावा होना चाहिए और बेल्ट या चमड़े का पर्स पास से हटा दें। बेल्ट पहन के कोई भी हवन नहीं करेगा, चमड़े का पर्स लेके कोई हवन नहीं करेंगे। लज्जाया रक्षणं परं देहानं ब्रह्मणं शान्ति प्रयच्छति। जय श्री राम। सर्वोपचार्थे गन्धक्षपुष्पाणि समर्पयामि। ओम नाभ्यासीदन्तक्षपुंसे अपने सामने 12:30 वो 12:30। आत्मनि मध्ये मात्र पोषणं जलं समर्पयामि। बड़े। हरि ओम। अग्निदूतं पुरोदधेह व्यावाहं देवा साधयदिहमग्निं प्रज्वलितं वन्दे जातवेदं हुतासनं सुवर्णवर्णमलं समृद्धं विश्वतो मुखाग्नये नमः। ताण्डवोत्राय नमः। एक बार एक बार अभी आप साकल बाद में पहले छोड़ना भी साकल नहीं छोड़ना, ठीक है। ओम प्रजापतये स्वाहा। इदं प्रजापतये नमः। ओम इंद्राय स्वाहा। इदमिन्द्राय नमः। ओम अग्नये स्वाहा। इदमग्नये नमः। ओम सोमाय स्वाहा। इदं सोमाय नमः। ओम प्रजापतये स्वाहा। इदं प्रजापतये नमः। ओम भू स्वाहा। इदमग्नये नमः। ओम भुवा स्वाहा। इदं वायवे नमः। ओम स्वः स्वाहा। इदं सूर्याय नमः। हम लोग साकल्य छोड़ेंगे और स्वाहा बोलेंगे। ये उंगली कोई नहीं लगाएगा, हाँ ये वाला उंगली कोई नहीं लगाएगा। सभी लोग स्वाहा बोल के आहुति छोड़ेंगे, ठीक है। स्वाहा जरूर सब लोग बोलें, मुंह से स्वाहा स्वाहा बोलना है आप लोग को, तब हवन का फल मिलेगा, नहीं तो कितना भी डाल लीजिए नहीं मिलेगा, इसलिए कि मुंह से बोलना पड़ेगा। जय जय श्री सीताराम। हम लोग थोड़ा थोड़ा डालेंगे, स्वाहा जरूर बोलेंगे। हरिः ॐ वा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानिगमधमा त्वमजासिगणधमं गणपतये नमः स्वाहा। ॐ पिताय नमः स्वाहा। ॐ देवताभ्यां नमः स्वाहा। स्वाहा। नमः स्वाहा। हरि ओम आग्नेय सावर्तमानो निवेशन मृतं मृतं च हिरण्येन सवितार्थेन देवो जाति भुवनानि प्रसन्नं घृणसूर्याय नमः स्वाहा। ॐ देवा सपन्दकं सुधं महते क्षत्राय महते ज्येष्ठाय महते जानराज्याय दृश्यन्द्रियाय इमां विषेखवोमि राजा सोमस्माकं ब्रह्मणानं सोमाय नमः स्वाहा। दिवः मुदते पृथिव्यायं मापागुं भौमाय नमः स्वाहा। स्वाग्ने प्रतिजागृहीतमिष्ठा पूर्ते सतये नमः स्वाहा। ॐ अन्नातस्थितो रसं ब्रह्मणा व्यविवक्षत्रं पयः सोमं प्रजापतिरितेन चमिदं विपानकं शुक्रमन्दसायेन्द्रसेन्द्रियामिदं पयो मतं मधुं शुक्रायन्त्रं संसनिश्चराय नमः स्वाहा। ॐ कया निस्त्रा भुवदूती तदा वृतः सखा कया सतिष्ठया वृतां राम रावे नमः स्वाहा। ॐ केतुं प्रणवन्नकेतवे पेशोमर्जवे सुखद्रजायतः स्वाहा। ॐ अधिदेवताभ्यां नमः स्वाहा। ॐ प्रत्यदेवताभ्यां नमः स्वाहा। ॐ पंचलोकपाल देवताभ्यां नमः स्वाहा। पंचलोकपाल देवताभ्यां नमः स्वाहा। सर्वतो भद्रदेवतामिदं विष्णु विचक्रमे त्रेधा निते पदं वा समूढमस्य पतुं सुरे स्वां विष्णवे नमः स्वाहा। ॐ ब्रह्मणे स्वाहा। ॐ सोमाय स्वाहा। ॐ ईशानाय स्वाहा। ॐ इन्द्राय स्वाहा। ॐ अग्नये स्वाहा। ॐ यमाय स्वाहा। ॐ निरतये स्वाहा। ॐ वरुणाय स्वाहा। ॐ वायवे स्वाहा। ॐ अष्टवसुभ्यो स्वाहा। ॐ एकादशरुद्रेभ्यो स्वाहा। ॐ द्वादश आदित्यभ्यो नमः स्वाहा। ॐ अश्विनीकुमारेभ्यो नमः स्वाहा। ॐ विश्वेभ्यो देवेभ्यो नमः स्वाहा। ॐ पितृभ्यः स्वाहा। ॐ सप्तेभ्यो नमः स्वाहा। ॐ भूतनागेभ्यो नमः स्वाहा। ॐ गन्धर्वाप्सराभ्यो नमः स्वाहा। ॐ स्कन्धाय नमः स्वाहा। ॐ नन्दीश्वरशूलाय नमः स्वाहा। ॐ महाकालाय स्वाहा। ॐ प्रजापतये स्वाहा। ॐ दुर्गायै स्वाहा। ॐ विष्णवे स्वाहा। ॐ पितृभ्यः स्वाहा। ॐ शत्रुभ्यो नमः स्वाहा। ॐ गणपतये स्वाहा। ॐ अद्भ्यः स्वाहा। ॐ मरुद्भ्यः स्वाहा। ॐ पृथिव्यै स्वाहा। ॐ तरुभ्यः स्वाहा। ॐ सप्तसागरेभ्यो नमः स्वाहा। ॐ मेरवे नमः स्वाहा। ॐ गदायै स्वाहा। ॐ त्रिशूलाय स्वाहा। ॐ वज्राय स्वाहा। ॐ शक्तये स्वाहा। ॐ दण्डाय स्वाहा। ॐ खड्गाय स्वाहा। ॐ पाशाय स्वाहा। ॐ अंकुशाय स्वाहा। ॐ गौतमाय स्वाहा। ॐ भरद्वाजाय स्वाहा। ॐ विश्वामित्राय स्वाहा। ॐ कश्यपाय स्वाहा। ॐ जमदग्नये स्वाहा। ॐ वसिष्ठाय स्वाहा। ॐ अत्रये स्वाहा। ॐ अरुन्धत्यै स्वाहा। ॐ इन्द्रै स्वाहा। ॐ कौमार्यै स्वाहा। ॐ ब्रह्मण्यै स्वाहा। ॐ वराहाय स्वाहा। ॐ चामुण्डाय स्वाहा। ॐ वैष्णव्यै स्वाहा। ॐ माहेश्वर्यै स्वाहा। ॐ गौरी पद्मा। ॐ प्रेतभूषणै स्वाहा। ॐ धूलिताय स्वाहा। ॐ विकटाय स्वाहा। ॐ घोराय स्वाहा। ॐ कपालाय स्वाहा। ॐ लांगल्यै देवी स्वाहा। जितने वेदी में देवता थे सबकी आहुति हो गई, तो सब लोग श्रीमद् भागवत का जो मूल पाठ है उससे आहुति देंगे। और जिनकी आहुति डल गई वो एक बार अग्नि में डलवा दो और समधा डलवा दो, फिर दोबारा बाद में डालते रहना। जो भर गए दोना उनको डाल दीजिए, जिससे एक साथ अग्नि बुझे नहीं। और जहां अग्नि जल रही है उसकी चारों ओर डालें, बीच अग्नि पे न डालें। बीच अग्नि पर कोई भी नहीं डालेगा, चारों ओर अंदर डाल दीजिए। अग्नि बचा के, अग्नि की ज्योति को बचा के डालिए। समिधा डाल दो और सबको साकल्य दे दो, जिन पे नहीं है उनको। अग्नि न बुझे, समिधा भी चारों ओर लगाइए, बीच में पूर्णाहुति का घट आएगा। देखो अग्नि के ऊपर मत डालिए, अग्नि बचा के डालो। धुआं नहीं होना चाहिए, अग्नि को बचा के डालिए, अग्नि को बचा के डालिए। जय। बैठ जाएं अपने अपने आसन पर, सब लोग बैठ जाइए। पुरुष हैं वो न्यास करें, माताएं शांत बैठी रहें। पुरुष न्यास करेंगे। लांगुष्ठाभ्याम नमः, क्लीं कर्णीभ्याम नमः, क्लौं मध्यमाभ्याम नमः, क्लैं अनामकाभ्याम नमः, क्लौं कनिष्ठकाभ्याम नमः, क्लह कर्कर्तर पृष्ठाभ्याम नमः, क्लां हृदयाय नमः, क्लीं सरसे स्वाहा, ओं सखाय वसट, क्लैं कवचाय हों, क्लौं नेत्रत्रयाय वसट, क्लां अस्त्राय फट। ध्यान करिए। ओम नमो भगवते वासुदेवाय। कस्तूरी तिलकम ललाट पटले वक्षस्थले कौस्तुभम नासाग्रे वरमौक्तिकं करतले वेणुं करे कंकणम सर्वांगे हरिचंदनम सुललितं कंठे च मुक्तावली गोपश्री परवेष्टितो विजयते गोपाल चूड़ामणि। ओम नमो भगवते वासुदेवाय स्वाहा। श्री शुकुवाच स्वाहा। नमो धर्माय महते स्वाहा। सब बोलेंगे। नमो धर्माय महते नमः कृष्णाय वेदसे ब्राह्मणेभ्यो नमस्कृत्य धर्मान् वक्षे सनातन स्वाहा स्वाहा। एतद्व कथितं विप्रा विष्णोश्चरितमद्भुतं भद्रे यदिहं पृष्टो नराणां पुरुषोचितं स्वाहा स्वाहा। अत्र संकीर्तितः साक्षात् सर्वपापहरो हरि नारायणो हृषीकेश भगवान सात्वतां पतिं स्वाहा। ब्रह्म परमं गुह्यं जगतः प्रभवाप्यं ज्ञानं चतुत्पाख्यानं प्रोक्तं विज्ञानसंयुतं स्वाहा। समाख्यातो वैराग्यं च तदाश्रम परीक्षितम् उपाख्यानं नारदाख्यानमेव च स्वाहा। प्रायोपवेशो राजर्षे विप्रशापात् परीक्षितः सुखस्य ब्रह्मर्षभस्य संवादश्च परीक्षितः स्वाहा। योगधारणयोत्क्रान्तिं संवादो नारदाजयो अवतारानुगीतं च सर्ग प्राधानिको कृतः स्वाहा। विरोद्धव संवाद क्षत्रमैत्रेयोस्ततः पुराण संहितां प्रश्नो महापुरुष संस्थितः स्वाहा। प्राकृतक सर्ग सप्त वैकृतकाश्चै ततो ब्रह्माण्ड संभूति वैराजा पुरुषो यतः स्वाहा। कालस्य स्थूल सूक्ष्मस्य गतिं मध्य समुद्भवा भुवा उद्धरणं भोधेरि हिरण्याक्ष अवधो यथा स्वाहा। रुद्रत्रियग्वाक्सर्गो रुद्रसर्गस्तथैव च अर्धनारी नरस्याथ यतः स्वायं भुवो मनु स्वाहा। तद्रूपां च या स्त्रियमाद्यां प्रतोत्तमां सन्तानोधर्मपत्नीनां कर्दमस्य प्रजापते स्वाहा। अवतारो भगवतः कपिलस्य महात्मना देवहूत्यास्य संवादः कपिलेन च धीमतां स्वाहा। न ब्रह्म समुत्पत्तिर्दक्षज्ञ विनाशनम् ध्रुवस्य चर्तं पश्चात् प्रथौ प्राचीन वर्ष स्वाहा नारदश्चित संवादस्ततः प्रियव्रतं द्विजा नाभिस्ततोऽनुचर्तं ऋषभस्य व्रतस्य च स्वाहा। दीपवर्षसमुद्राणां गृह्णद्युग्वर्णनं ज्योतिश्चक्रसंस्थानं पातालनर्कस्थितिः स्वाहा। दक्षजन्मप्रतिभ्यस्तत्पुत्रीणां च सन्ततिं यतो देवासुरनरास्त्रियं नगखगादय स्वाहा। अष्टस्य जन्मनिधनं पुत्रे द्विजां देवतेश्वरस्य चरितं प्रह्लादस्य महात्मनः स्वाहा। मन्वन्तरानुकथनं गजेन्द्रस्य विमोक्षणं मन्वन्तरावतारास्य विष्णोरहैसरादय स्वाहा। नॉर्मं धान्वन्तरं मात्स्यं वामनं च जगत्पते क्षीरोदमथनं तद्वदमृतार्थे दिवौकुशां स्वाहा। देवासुरमहायुद्धं राजवंशानुकीर्तनं इक्षाकुजन्मं तद्वंशं सुद्युम्नस्य महात्मनः स्वाहा। एलोपाख्यान मंत्रोक्तं तारोपाख्यानमेव च सूर्यवंशानुकथनं ससादाध्यानकादय स्वाहा। कन्यं चाप्सर्याते कुस्थस्य च धीमतः खट्वाङ्गस्य मां धातु सौवरे सगरस्य च स्वाहा। रामस्य कौशलेन्द्रस्य चरितं किल विशापहं निमेरङ्गपरित्यागो जनकानां च सम्भव स्वाहा। रामस्य भार्गवेन्द्रस्य नक्षत्रकरणं भुवायलस्य सोमवंशस्य यातेन हुषस्य च स्वाहा। तौष्यन्ते भृतस्यापि सन्तनो तत्सुतस्य च याति ज्येष्ठपुत्रस्य यदुर्वंशानुकीर्तितः स्वाहा। यवतावतीर्णो भगवान् कृष्णाक्षो जगदीश्वर वसुदेव गृहे जन्मे ततो वृद्धिश्च गोकुले स्वाहा। तस्य कर्माण्यपाराणि कीर्तितानि सुरद्विषा पूतना स्वयपानसक्तोच्चाटनं शिशो स्वाहा। प्रावर्तस्य निष्पेष तथैव वक्वत्सयो धेनुकस्य स भ्रातुप्रलम्बस्य च संशय स्वाहा। गोपानां च परित्राणं दावाग्ने परशर्पता दमनं कालीयस्याहेर्महाहेर्नन्नमोक्षणं स्वाहा। चर्यां तु कन्यानां यत्र तुष्टोच्युतो व्रतैः प्रसादो यज्ञपत्नीभ्यो विप्राणां च अनुतापनं स्वाहा। गोवर्धनोद्धारणं च सकृष्य सुरवेरथ यज्ञाभिषेक कृष्णस्य स्त्रीभिः क्रीडा चुरात्रिषु स्वाहा। शङ्खचूडस्य दुर्बुद्धे वधोरिष्टस्य केशिना क्रूरागमनं पश्चात् प्रस्थानं रामकृष्णयो स्वाहा। स्त्रीणां विलापस्य मथुरालोकनं तथा गजमुष्टचारुणा कंसादीनां च यो वधः स्वाहा। कस्यानयनं सूनो पुनः सन्दीपने गुरो मथुरायां निविशतां यच्चक्रस्य यत्प्रियं स्वाहा। मथुरायां निविशतां यच्चक्रस्य यत्प्रियं कृतौ रामाभ्यां तेन हरणाद्विज स्वाहा। जरासन्नसमानीतशन्यस्य बहुशो वधः घातनं यवनेन्द्रस्य कुशस्थल्यां निवेशनं स्वाहा। आदानं पारिजातस्य सुधर्मायां सुरालयात् रुक्मिण्यां हरणं युद्धे प्रमथ्यं दृष्टो हरे स्वाहा। रश्यमृणं युद्धे बाणस्य वृकन्तनं प्राग्ज्योतिष्पतिं हत्वा कन्यानां हरणं च यत् स्वाहा। जयद्रपोण्डक्षाल्वानां दन्तवक्त्रस्य दुर्मते सम्मरोदविदपीठो मुरः पञ्चजनादय स्वाहा। स्वाहा स्वाहा बोलिए सब लोग शांत हैं। महात्मं च वदस्तेषां वारणस्य च दाहनं भारावतरणं भूमे निमित्तीकृत्य पाण्डवान् स्वाहा। विप्रशापापदेशेन सिंहार स्वकुलस्य च उद्धवस्य च संवादो वासुदेवस्य च अद्भुत स्वाहा। यत्रात्मविद्यम् अखिला प्रोक्ता धर्मविनिर्णय ततो मर्त्परित्याग आत्मयोगानुभावतः स्वाहा। युगलक्षणवृत्तिश्च कलौ नृणामुपप्लव चतुर्विधश्च प्रलयम् उत्पत्तिस्त्रिविधा तथा स्वाहा। देहत्यागश्च राजर्षे विष्णुरातस्य धीमतः शाखा प्रणयनं ऋषे मार्कण्डेयस्य तत्कथा स्वाहा। महापुरुषविन्यास सूर्यस्य जगदात्मना इति चोक्तं द्विजश्रेष्ठ यत्पृष्टोऽहं ह्यात्मिव लीलावतार कर्माणि कीर्तानि सर्वस स्वाहा। स्खलिताश्चार्ता क्षुत्वा वा विंशो ब्रुवन् हरे नमः इत्युच्यते मुच्यते सर्वपातका स्वाहा। संकीर्तिमानो भगवान् अनन्त श्रुतानुभावो व्यसनैः पुंसां प्रवेश्य चित्तं विदनोत्यशेषम् यथा तमोर्को भ्रमिवातिवात स्वाहा। गिरस्ता हत्तीर सत्कथा न कथ्यते यद् भगवान् अधोक्षज स तदेव सत्यं तद्वैव मंगलम तदेव पुण्यं भगवद्गुणोदयं स्वाहा। तदेव रम्यं रुचिरं नवं नवं तदेव श्वासन्मनसो महोत्सवं तदेव शोकारणवशोषणं नृणां यदुत्तमश्लोकेशो न गीयते स्वाहा। न तत्पश्चित्रपदं हरेर्यशो जगत्पवित्रं प्रगणीत कर्हिचित तद्ध्वंसतीर्थ न तु हंस सेवितं यत्राच्युतस्तत्र हि साधवो मला स्वाहा। सवाग्विसर्गो जनतागसम्प्लवो यस्मिन् प्रतिश्लोकमबद्धवत्यपि नमान्नन्तश्चेतोऽङ्कितानि शृण्वन्ति गायन्ति गृह्णन्ति साधवः स्वाहा। नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शश्वतभद्रमीश्वरे न हर्पितं कर्म यदपयत्नोत्तमं स्वाहा। श्रियामेव परिश्रमं परो वर्णाश्रमाचार्तपश्रुतादिषु अवेस्मृति श्रीधरपादपद्मयो गुणानुवाद श्रवणाद्भिर्हरे स्वाहा। अवेस्मृति कृष्णपदारविन्दयो क्षिणोति भद्राणि समन्तनोति च सत्त्वस्य शुद्धिं परमात्मभक्तिं ज्ञानं च विज्ञानविरागयुक्तं स्वाहा। यूयं तु जाग्रयावत् भूरिभागा यस्य स्वदात्मन्यखिलात्मभूतं नारायणं देवं देवमीशं मजस्रभावा भजता विवेश्य स्वाहा। स्वाहा च संस्मारितात्मतत्त्वं श्रुतं पुरा मे परमर्षवक्त्रात् प्रायोपवेशेन ते परीक्षिता सदसृषीणां महतां च शृण्वतां स्वाहा। एतद्व कथितं विप्रा कथनीयोरुकर्मणा महात्मं वासुदेवस्य सर्व अशुभ विनाशनं स्वाहा। य एव श्रावयन्नित्यं यामक्षणमनन्यधि श्रद्धावान् योऽनुशृणुयात् पुनन्नत्यात्मानमेव स स्वाहा। द्वादश्यायाम् एकादश्यायां वा शृण्वन्नायुष्मान् भवेत् पठन्त्यश्ननन् प्रियस्तत्तो भवत्यापाप्तिकी स्वाहा। पुष्करे मथुरायां च द्वारवत्यां यतात्मना उपोष्य संहितामेतां पठित्वा मुच्यते भयात् स्वाहा। देवता मुनयः सिद्धा पितरो मानवो नृपा यक्षन्ति कामान् गृणत शृण्वन्तु यश कीर्तनात् स्वाहा। ऋचो यजूंषि सामानि द्विजोऽधीत्यानुविन्दते मदकुल्यां घृत्कुल्या पैकुल्याश्च तत्फलं स्वाहा। पुराणसंहितामेतामधि प्रज्ञां राजन्यो ददमे निखिलां वैश्यो निधपतित्वं च शूद्र शुद्धेत पातकात् स्वाहा। कलिमलसंहति कालनो अखिलेशो हरिरितरत्र न गीयते हवीक्षणम् इह तु पुनर्भगवान् शेषमूर्तिं परिपठितोऽनुपदं कथा प्रसङ्गैः स्वाहा। तमहमजनन्तमात्मतत्त्वं जगदुदयस्थितसंयमात्मशक्तिं द्युपतिभिरजशक्रशङ्क्राध्यै दुर्वसतिमा अच्युतं नतोऽस्मि स्वाहा। उपचित नवशक्तिभिः स्व आत्मन्युपरिचिति स्थिरजङ्गमलामालयाय भगवत उपलब्धि मात्र धामने सुरशुभाय नमः सनातनाय स्वाहा। स सुख निवृत्त चेता तद्दव्युस्तान्यभावोऽप्यजित रुचिर्लीला कृष्णसारस्तदीयं व्यतनुत कृपयां यस्तत्त्वदीपं पुराणं तमखिल व्रजनिघ्नं व्यासशूनं नतोऽस्मि स्वाहा। ॐ श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादश स्कन्धे द्वादश स्कन्ध निरूपणं नाम द्वादशोऽध्याय स्वाहा। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमः। ॐ नमो भगवते वासुदेवाय स्वाहा। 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 ओम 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 नमो भगवते वासुदेवाय स्वाहा। दिग्पाल बलि, क्षेत्रपाल बलि कराएं, फिर पूर्णाहुति के समय हम आ जाएंगे। संकल्प कराइए। ये क्या लाए हैं? क्या है? खीर वहाँ दीजिए हवन में, वहाँ काम आएगी। यहाँ तो एक थाली भोग की लगा दीजिए, बाकी दोनों भर के वहाँ दीजिए 5 आहुति के लिए। पंडित जी के पास रखिए। दस दिक्पाल कराइए। और क्षेत्रपाल कौन है व्यवस्था? हाँ कराइए, समय हो रहा है। ओम विष्णु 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 श्रीमद संकल्प लेंगे। 3 बार से विष्णु विष्णु बोलेंगे। ओम विष्णु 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 श्रीमद्भागवतो महापुरुषस्य विष्णुराज्ञः प्रवर्तमानस्य अद्ध ब्राह्मणो अपराधे श्वेतवाराः कल्पे वैवस्वतमन्वन्तरे युगे कलयुगे कल्पसंचरणे जम्बुद्वीपे भारतवर्षे भारतखण्डे आर्यावर्ते देशान्तर्गते पुण्यकौशल क्षेत्रान्तर्गते बलौदा बाजार मण्डलान्तर्गते सुहेला नगरान्तर्गते विक्रम सके 2082 विक्रम सके पौषमासे शुभे शुक्लपक्षे अष्टम्यां तिथौ रविवासरान्वितायां मानस्य मुखोत्पन्नस्य सत्पुरुषस्य कर्मणः करिष्ये तद्गतेन तस्य हवन निमित्तार्थे 10 दिक्पाल क्षेत्रपाल दिक्पाल बलि कर्मणः तस्य संकल्पं कुर्यात् जागृतो दूरं दैवन्तासु संकल्पस्तु संकल्प सिद्धिरस्तु। ओम सांगाय सपरिवाराय सयुधाय शक्तिकाय सकुटुंबाय सपरिवार मानस्य आयु कर्ता क्षेम कर्ता शांति कर्ता पुष्टि कर्ता तुष्टि कर्ता निर्मुक्ता वर्धो भवः अनेन बन्दानेन प्रियन्तां नमः। दिक्पालिभ्यो नमः। पूर्व दिशा से जलाना शुरू करें। जो पूर्व में है वो अपने आगे, पूर्व से दक्षिण होते हुए। उधर क्षेत्रपाल जाएगा, उसके लिए रास्ता छोड़ दें। जो बच्चे बैठे हों उनको हटा दीजिए। जो बच्चे रास्ते में बैठे हैं या लोग, वो सब रास्ते से हट जाएं। क्षेत्रपाल को जाने के लिए रास्ता छोड़ दें। थोड़ी समझा डाल दीजिए संतोष जी, लकड़ी डाल दें वन कुंडी में। कुछ अग्नि में समिधा डाल के जिनकी आहुति हो गई हो वो थोड़ा थोड़ा बस पूर्ण आहुति को रखो, बाकी सब डलवा दो। थोड़ा थोड़ा पूर्ण आहुति के लिए रखिए और जो आहुति हो गई वो साकल्य डलवा दीजिए अग्नि में, जब तक क्षेत्रपाल आ रहा है। ओम इंद्राय स्वाहा, ओम अग्नये स्वाहा, ओम यमाय स्वाहा, ओम निरतये स्वाहा, ओम वरुणाय स्वाहा, ओम वायवे स्वाहा, ओम सोमाय स्वाहा, ओम ईश्वराय स्वाहा, ओम ब्रह्मणे स्वाहा, ओम अनंताय स्वाहा, ओम इंद्रादिकालिभ्यो नमः स्वाहा, ओम सपरिवाराय स्वाहा, ओम हिंकृताय स्वाहा, ओम हिंकाराय स्वाहा, ओम क्रंदते स्वाहा, ओम क्रंदते स्वाहा, ओम प्रोथते स्वाहा, ओम प्रमोथाय स्वाहा, ओम गंधाय स्वाहा, ओम गताय स्वाहा, ओम निविष्टाय स्वाहा, ओम भोगविष्टाय स्वाहा, ओम संदिताय स्वाहा, ओम बलगते स्वाहा, ओम आसीनाय स्वाहा, ओम शयनाय स्वाहा, ओम तापते स्वाहा, ओम जागृते स्वाहा, ओम पूजते स्वाहा, ओम प्रबुद्धाय स्वाहा, ओम भुजंगमाणाय स्वाहा, ओम चेताय स्वाहा, ओम स्वाहोपस्थिताय स्वाहा, ओम यनाय स्वाहा। कहाँ है क्षेत्रपाल को बुलाइए, नहीं आया। जब तक इन सबकी आहुतियों की साकल्य को डाल दीजिए। एक मिनट आ गया, हाँ तो पहले क्षेत्रपाल को दे दीजिए। किसी चौराहे पर या कहीं पेड़ के नीचे रख दो जहां कोई छुए नहीं, और हाथ पैर धो के आना वापस, पत्तल वहीं रख देना, हाथ पैर धो करके फिर वापस आना, जो दक्षिणा है उसे तुम ले लेना। ये रास्ता छोड़ दो, ये जो बच्चे बैठे हैं रास्ते में ये सब हटाइए, बालक जो रास्ते में बैठे हैं एक बगल हो जाओ ना, कई बार कहा है एक बगल हो जाओ। बालाजी चलो शुरू करो, देर मत करिए, बाकी लोग सिर कर मंत्र बोलिए आचार्य। देखना नहीं। ओम नमो वै क्षेत्रपालस्तां भूत प्रेत गणैः पूजावलिं ग्रहाणेदं सम्मो भवतु सर्वदा। ओम अनेन बलिदानेन क्षेत्रपाला प्रियन्तां नमः। दे दो उसे और जल हाथ में लो ना, पीछे जल हाथ में लो बालाजी, जल छींटते जाओ दरवाजे तक, बस दे दो। आप जल छींटते जाओ, हाथ बुलाओ बालाजी, चलो जाओ, जाइए उधर, पीछे न देखें, सीधा जाइए, जाओ हो शांति। बोलो देव शांतिरंतर्षगुं शांतिः पृथिवी शांतिरापः शांतिरोषधयः शांतिः वनस्पतयः शांतिर्विश्वे देवाः शांति ब्रह्म शांतिः सर्वगुं शांतिः शांतिरेव शांतिः सा मा शांतिरेधि यतो यतः समीहते ततो नो अभयं कुरु सन्नः प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु पुनन्तु मां देवजनः पुनन्तु मनसार्यः पुनन्तु जातवेदः पुनीह माम्। बीच में मत डालिए, को जलने दीजिए। एक बार नहीं करके सबका डाल दो, कोने से कोने में डाल दो, अग्नि को जलने दो बीच में। कुछ लग समझा डाल दो, समझा चारों बगल लगा दो। ये बड़ी जो लकड़ी है अच्छा घुन लगी है तो चारों बगल डाल दो। बट कहाँ है? अरे तो भुरभुर से जल जो है फैला के जल दे भुरभुर से। ये डालेंगे आप खड़े हो जाए। अरे डलिए बाद में डलिए। हाँ ये तो डल ही। एक उनकी माता केवल हाथ लगाएंगे, आप डालेंगे। अरे तुम्हें मालूम है कि नहीं तुलसी की लकड़ी के आहुति देते ब्रह्म के प्राप्ति होते तुलसी की लकड़ी से हवन दे से। सबका डल गया साकल ले। बाद में एक के ऊपर एक नहीं डालोगे, ये लोग हट जाएंगे तब आराम आराम से। और अग्नि नहीं बुझनी चाहिए, ऐसा नहीं कि एकदम से डालते और अग्नि बुझ जाए। एकदम घुरुन थोड़े। हरि ओम पूर्णा दर्वी परापत सुपूर्णा पतवस्नेह सतक्रतो ओम मूर्धानं दिवो अयतिं पृथिव्या वैश्वानरमृतः जातमग्निमा कविगुंसम् जमधितिं जनानां मा सन्ना पात्रजनयन्त देवाः पुणातुनुच्यते पुनस्तु पूर्णमादा पूर्णमेवाय शिष्यते स्वाहा। वासुदेवाय स्वाहा। आप लोगों के जो साकल ले डालो जल्दी। जो भी साकल है ऐसे डालना आराम से ऐसे। चलिए आप लोग ले लो ना एक बार में सबका। यहाँ सब आएंगे तो दिया वगैरह बुझा देंगे, सबका ले लो। सब सब ले एक साथ दे दो। एक अखबार में सबका दे दो और अग्नि नहीं बुझनी चाहिए। अलग डालिए, अग्नि पे क्यों डाल रहे हैं? हम कह रहे हैं अग्नि से अलग डालो, अग्नि पे नहीं। अग्नि बुझ जाएगी तो धुआं हो जाएगा, साकल्य को ग्रहण कर लेगी अग्नि धीरे धीरे। अग्नि नहीं बुझनी चाहिए, अग्नि से अलग डालिए। उधर कहाँ धुआं हो रहा है, जहाँ कोने में धुआं है वहाँ डालिए, अग्नि में मत डालिए। अग्नि को जलने दीजिए। हो गया? और ये दे दे। हरि ओम वसोः पवित्रमसि धुक्षवोरुधारा वसोः सदमसि धुक्षवोरुधारा पयस्वतिः प्रदिशः सन्तु महिजम्मा। में जल भर के आप सब बैठ जाएं और इनको टच करेंगे एक दूसरे से करके। सब राम कुमार जी से टच हो जाए एक दूसरे को छू के। ऐसे नहीं कि सभी राम कुमार जी को छुए, बैठ जाइए वहीं बैठिए, ऐसे हाथ को जाना चाहिए। यहाँ बीच में कोई आ जाओ। यहाँ बैठो, इधर आइए, यहाँ बैठो। एक यहाँ दो जने यहाँ बैठिए, आ जाइए। एक दूसरे के हाथ में से पकड़ लो। हाथ को हटाइए, हाथ डालिए। ओम आचमनी मध्ये पात्रं पोषणं जलं समर्पयामि। अब आरती हो उसके पहले 3 संकल्प राम कुमार जी से कराइए और फिर सब लोग उधर जिधर राम कुमार जी हैं उस साइड में खड़े होकर आरती करेंगे और भागवत के बीच में कोई नहीं खड़ा होगा। यहाँ अग्नि और भागवत के बीच में कोई भी खड़ा नहीं होगा, सब लोग पीछे से आरती करेंगे। और उसके बाद 4-4 परिक्रमा कीर्तन करते हुए श्रीमन नारायण नारायण करते हुए लगाएंगे। ये जो भागवत की ओर पीठ करके बैठे हैं ये सब यहाँ से हटिए, उधर जाइए, सामने सामने उधर जाएं, राम कुमार जी के पीछे, राम कुमार जी के पीछे जाइए, वहां से आरती होगी। यहाँ भागवत के बीच में कोई खड़ा नहीं होगा। हो गया, आरती प्रज्वलित करिए, खड़े हो जाइए, फिर आरती करिए। सब लोग उधर पीछे से ही आरती करेंगे, धीरे धीरे। और आरती के बाद फूल अग्नि में नहीं डालेंगे, फूल बाहर डालेंगे और 4-4 परिक्रमा बड़े घेरा से कीर्तन करते हुए लगाएंगे, पास में नहीं लगाएंगे, दूर से लगाएंगे, जिससे सब लोगों की परिक्रमा हो जाए। खड़े हो जाए, आरती करें। बालाजी जय जगदीश हरे बोलो, माइक लेके वहां, और भागवत के बीच में मत आना। दो आरती दे दो, एक से सब लोग करेंगे, एक से जो यजमान के परिवारजन हैं वो लोग करेंगे। फैल करके खड़े हो जाइए, सबका नंबर आएगा, एक के ऊपर एक ने चढ़े, आगे अग्नि है, इसलिए थोड़ा पीछे होके खड़े हो जाइए। और यहाँ भागवत के बीच में से कोई क्रॉस नहीं करेगा, आरती के बीच में कोई भी, याद रखिए, चाहे फोटोग्राफर हो, चाहे पंडित हो, चाहे आप लोग हो। एक आरती मुख्य यजमान परिवार को दे दो, एक सबको दे दो, और बोलिए ओम जय जगदीश हरे स्वामी, जय जगदीश हरे। भक्त जनों के संकट, दास जनों के अवगुण क्षण में दूर करे। ओम जय जगदीश हरे। जो ध्यावे फल पावे, दुख बिन से मन का स्वामी, दुख बिन से आरती दूसरों को देते रहे, सुख दूसरों को देते रहे। आवे श्याम सुंदर घर आवे, कष्ट मिटे तन का। ओम जय जगदीश हरे। मात पिता तुम मेरे, शरण गहूँ मैं किसके। जो आरती कर चुके वो पीछे हटे, आरती कर चुके वो पीछे हटे, दूसरों को आगे दें। न दूजा प्रभु बिन और न दूजा, आस करूँ मैं किसकी। आरती करने वाले आगे आए, जगदीश आरती आगे से करें तुम पूर्ण और आरती करके हटते चले। तुम अंतर्यामी स्वामी, तुम आरती करके हटते चले, दूसरों को देते चले। ब्रह्म परमेश्वर परम पिता परम, दूसरों को देते चलिए सबके स्वामी। ओम जय जगदीश हरे। रास्ता कर दो आचार्य। करुणा के सागर तुम पालन करता स्वामी, तुम रक्षा करता। मैं मूरख खल कामी, मैं सेवक तुम स्वामी, कृपा करो भरता। ओम जय। तुम हो एक अगोचर सबके प्राणपति, स्वामी सबके प्राणपति। किस विध मिलूं दया मैं, कैसे आऊं कृपा मैं तुमको मैं कुमति। ओम जय जगदीश हरे, दीन बंधु दुख हरता ठाकुर तुम मेरे, स्वामी रक्षक तुम मेरे। अपने हाथ उठाओ अपनी शरण लगाओ, द्वारे ओम जय जगदीश हरे। विषय विकार आरती कोई भी नहीं लेगा, केवल आरती करिए। स्वामी कष्ट हरो देवा, श्रद्धा भक्ति बढ़ाओ, ईश्वर प्रेम बढ़ाओ, संतन की सेवा। ओम जय जगदीश हरे। लेना नहीं, आरती लेंगे नहीं, केवल करेंगे। हरे दीन बंधु दुख हर ठाकुर तुम मेरे, स्वामी रक्षक तुम मेरे। अपने हाथ उठाओ अपनी शरण लगाओ, द्वार परम तेरे। ओम जय जगदीश हरे, विषय विकार मिटाओ, ओ पाप हरो देवा, स्वामी कष्ट हरो देवा। श्रद्धा भक्ति बढ़ाओ, ईश्वर प्रेम बढ़ाओ, संतन की सेवा। ओम जय जगदीश हरे। तन मन धन सब कुछ है तेरा, स्वामी सब कुछ है तेरा। तेरा तुझको अर्पण, प्रभु जी का प्रभु को समर्पण, क्या लागे मेरा। ओम जय जगदीश हरे। त्रिगुण स्वामी जी की आरती जो कोई नर गावे, स्वामी प्रेम सहित गावे। कहत शिवानंद स्वामी मन भजत हरि हर स्वामी, मन वांछित फल पावे। ओम जय जगदीश हरे, स्वामी जय जय दीनानाथ हरे, भगवान जय जय सीताराम हरे, भगवान जय जय राधे श्याम हरे। भक्त जनों के संकट, दास जनों के अवगुण, बंसी वाला दूर करे। ओम जय जगदीश हरे। ओम कर्पूर गौरम करुणावतारम, संसार सारम भुजगेन्द्रहारम, सदा वसन्तं हृदयारविन्दे, भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रवणं त्वमेव, त्वमेव सर्वं मम देव देव। परिक्रमा करा के फिर पुष्पांजलि। और परिक्रमा ये चारों खंभाओं के बाहर से लगाएंगे, इसके अंदर से नहीं लगाएंगे। ये जो चार खंभे हैं इनके बाहर से लगाइए, और चार चार परिक्रमा कीर्तन करते हुए, क्योंकि अंदर सामग्री रखी है उनमें पैर पड़ेंगे और आप लोग फंस जाएंगे। इस खंभे के बाहर से मुख्य यजमान आगे चले, बाकी के लोग पीछे चले। श्रीमन नारायण नारायण नारायण, श्रीमन नारायण नारायण नारायण। खंबा के बाहर चलिए, खंबा के अंदर नहीं। आप सबसे कह रहे हैं खंबे के बाहर से चलिए, खंबे के बाहर, खंबे के बाहर चलिए। माता जी खंबे के बाहर। श्रीमन नारायण नारायण नारायण, श्रीमन नारायण नारायण नारायण, भजमन नारायण नारायण नारायण, श्रीमन नारायण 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 भजमन नारायण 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 हरिमन नारायण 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 श्रीमन नारायण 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 लक्ष्मी नारायण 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 श्रीमन नारायण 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 सत्यनारायण नारायण नारायण श्रीमन नारायण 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 हरिमन नारायण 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 बदरी नारायण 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 श्रीमन नारायण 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 राम नारायण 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 कृष्ण नारायण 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 हरिमन नारायण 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 भजमन नारायण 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 जपमन नारायण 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 श्रीमन नारायण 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 हरिमन नारायण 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 रटमन नारायण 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 हरिमन नारायण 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 श्रीमन नारायण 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 हरिमन नारायण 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 जपमन नारायण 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 श्रीमन नारायण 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 जपमन नारायण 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 हरिमन नारायण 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 श्रीमन नारायण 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 हरिमन नारायण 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 सत्य नारायण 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 हरिमन नारायण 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 श्रीमन नारायण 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 हरिमन नारायण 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 भजमन नारायण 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 श्रीमन नारायण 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 हरिमन नारायण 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 भजमन नारायण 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 जपमन नारायण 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 श्रीमन नारायण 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 जिनकी चार परिक्रमा हो जाए वो रुक जाए, जिनकी चार हो जाए वो रुक जाए। चार परिक्रमा करके सभी लोग रुक जाएं, अपने अपने स्थान में खड़े हो जाएं। और उधर राम कुमार जी के पीछे और खड़े सारे होके सबको फूल दे दीजिए और बाद में आचार्यों को प्रणाम करेंगे, वो आपको भस्मी देंगे, तब उन्हें कुछ दक्षिणा दे देंगे। जिन जिनने हवन किया है तभी फल प्राप्त होगा। नारायण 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 श्रीमन नारायण नारायण। आचार्य पुष्पांजलि सबको फूल दे दीजिए, पुष्पांजलि कराइए। और अग्नि में फूल नहीं डालेंगे, अग्नि के बाहर छोड़ेंगे। अग्नि में हाथ कोई में नहीं। पुष्प ले लें और अग्नि में फूल नहीं डालेंगे, अग्नि के बाहर यहाँ पे फूल डालेंगे, ठीक है। हरि ओम आचये नद्यमयजन्त देवास्तानि धर्माणि प्रथमान्य सन्नाते हनाकं महिमानः सचन्त तत्र पूर्वे साध्याः सन्ति देवाः। हरि ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। हरि ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। हरि ओम गणाम्बिकायै च विद्महे सर्वशक्त्यै च धीमहि तन्नो गौरी प्रचोदयात्। हरि ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरि ओम महालक्ष्मै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। हरि ओम अंजनेजाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। सेवन्ति कामकुल चंपक पाटलब्जै पुन्नागति करवीर रसाल पुस्तै विलवा प्रवाल तुलसी दल मांजरी त्वां पूजयामि जगदीश्वर मे प्रसीद। नाना सुगंध पुष्पाणि यथा कालो भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वर गृहाणां मंत्र पुष्पांजलि सबको आरती दे दो। और अब आचार्यों से भस्मी लें, उन्हें प्रणाम करें और उन्हें कुछ दक्षिणा दें। आचार्य पहले मुख्य यजमान को भस्मी दीजिए और लगवाइए। कैसे कैसे पुरुष लगाएंगे शरीर में, माता केवल कंठ में लगाएंगी भस्मी और कहीं नहीं लगाएंगी, केवल अपने कंठ में लगाएंगी माता। पुरुष लगाएंगे मस्तक पर, सिर में, चोटी में। पहले माताओं को दो, उनको दो, राम कुमार जी को और उनके भाई को, फिर माताओं को। और प्रणाम करके आचार्यों को कुछ दक्षिणा दीजिए सब लोग। चलिए। एक और बैठ जाए जिससे सब प्रणाम कर सके, वहीं भस्मी देते रहिए। प्रणाम करते जाएं और दक्षिणा देते जाइए और भस्मी लेते जाइए। राम कुमार जी आपका कार्य हो गया हो तो सुनिए। आइए। पहले जो हमारे साथ आए ब्राह्मण मिला के कम से कम 12 ब्राह्मण और कुछ कन्याओं को, उसके बाद फिर सबको दूसरी साइड से एक संगत में, हाँ जहाँ आपने रखी हो जगह, तो घर में जो हमारे साथ के ब्राह्मण उनको और उनमें जो कम उपस्थित 12 की संख्या पहले पूरी करेंगे और उसके बाद में कुछ कन्याओं को उनको और फिर अनाउंस कर दीजिए कहाँ किसको कैसे प्रसाद देना है, कितनी व्यवस्था है। यहाँ हवन के बाद पहले ब्राह्मण भोजन होगा, उसके बाद जो लोग भी हवन में या कथा में आए हैं, श्री राम कुमार वर्मा जी के घर पर सबके प्रसाद की व्यवस्था है। सब लोग वहां जाएंगे और अपने अपने योग्यता अनुसार प्रसाद पाएंगे। जय श्री कृष्ण, जय श्री राम। हम चलें, आप जवाबदारी के साथ लेके ये भागवत भी लेके हमारे पास आएंगे, ये सब उनके नीचे लेके अब हम वो आए ना आए कोई बात नहीं। आप लोग भस्मी ले लें, उसके बाद राम कुमार जी के घर में ब्राह्मण भोजन के साथ सबके प्रसाद की व्यवस्था है। बिना प्रसाद पाए कोई नहीं जाएगा। ये प्रसाद किसी व्यक्ति का नहीं है, ये भागवत जी का है।